जाह्नवी शिबिरं ज्ञातुमिच्छति अधुना कार्यक्रमे सर्वेषां सहर्षं स्वागतम्। शिबिरस्य तीक्ष्णतम अभिप्राय मया दीयते। त्रिषु गुणेषु कः गुणः श्रेष्ठतम इति इदानीं चर्चासत्रम्। अत्र त्रयः दलाः सन्ति। रजसगुणदलः कृपया आगच्छतु। स्वागतम्। तमसदलः कृपया आगच्छतु। स्वागतम्। सात्विकगुणः च कृपया आगच्छतु। स्वागतं सर्वेषाम्। अन्नं ब्रह्मा रसो विष्णुं भोक्ता देवो जनार्दनम् इति प्रथम सत्रस्य विषयः। वयं प्रथमं रजसदलेन आरभेमः। अहं भोजनप्रिया अस्मि। अहं भोजनप्रिया अस्मि। लवणं कटुः विना भोजनं रुचिकरम् एव न भवति खलु। भवन्तः बिर्यानी श्रुतवन्तः वा? बिर्यानी ओदनं मरीचिकां लसुनं पलाण्डुं च योजयित्वा बिर्यानी ओदनम् एकं वारं आस्वादनं कुर्वन्ति चेत् सर्वे अमृतसेवनम् इव पल्लाण्डु पल्लाण्डु इति आनन्दपडुवन्ति। अहं तमोगुणप्रतिनिधि अवैदिका अस्मि। भो किमर्थं अस्माभिः किं भोजनं खादितव्यं चिन्तनीयम्? अहं तु गतसप्ताहस्य भोजनम् अपि खादितुं शक्नोमि। अतिशयोक्तिः। अतः समयस्य अपव्ययं न करोमि। अहम् आगामी सप्ताहस्य कृते कॉस्को आपणतः फ्रोज़न् फूड् आनेष्यामि। दोषपूर्णं वक्तव्यम्। राम राम सर्वेभ्यः। अहं प्रसादः अस्मि। यथा एकः हिंदीभाषायां पुरातन उक्ति अस्ति, जैसा खाए अन्न वैसा होए मन। यथा भगवद्गीतासु अस्ति, आयु सत्त्वबलारोग्य सुख प्रीति विवर्धना रस्या स्निग्धा स्थिरः हृदय आहारा सात्विका फलाः। साधु साधु। यथा रामचरितमानस ग्रंथे उत्तम तुम्हि निवेदित भोजन तर्हि वयं भगवत अर्पित सात्विक भोजनं खादामः। उदाहरणार्थं दुग्धं फलं शाका तण्डुलान् मिष्टान्निति। धन्यवादः। साधुवचनः। मम नाम अश्विनी। अहं सकामभक्ता रजोगुणप्रतिनिधि। अहम् आयुर्वेद पठायामि। मम पाठं श्रुत्वा सर्वे सम्यक् अस्ति समीचीनमस्ति इति सर्वदा प्रशंसां कुर्वन्ति। अहङ्कार वक्तव्यम्। एकनिमिषं महोदय। अहङ्कार। एकनिमिषम्। अहं ललितासहस्रनाम अध्ययनं करोमि। मम उच्चारण सर्वे बहु समीचीनमस्ति इति वदन्ति। अहं बहूनि आभरणानि इच्छामि। अतः महालक्ष्मी अष्टकं प्रतिदिनं पठामि। मिथ्यावचनम्। अहम् अज्ञानम् अस्मि। एते जनाः देवं विश्वसन्ति। वयं देवं कदापि न दृष्टवन्तः। किं यूयं देवं दृष्टवन्तः वा? अतः एतत् सर्वं त्यजतु। भोः, अहं
भयानकचलनचित्रं भोः शीघ्रं करोतु वयं न तिष्ठतु भोः तिष्ठतु। भयानकचलनचित्रं दृष्ट्वा मित्राणि भयभीतानि कर्तुम् इच्छामि। सम्यक् भोः तादृशमेव करणीयं। समयः नास्ति महोदय कृतवान्। शीघ्रं करोतु अहं तामसवर्गस्य प्रतिनिधिः। अहम् आलस्यम् अस्मि। अहं ह्यस्तनरात्रौ मनोरञ्जनकार्यक्रमानन्तरं प्रकोष्ठं गत्वा गीतं श्रुत्वा नर्तनं कृत्वा चलनचित्रं दृष्ट्वा अहं विलम्बेन निद्रां कृतवान्। चतुर्वादनपर्यन्तम् अतिशयोक्तिः भोः तिष्ठतु भोः। समयः नास्ति कमर्शियल् ब्रेक् आवश्यकमस्ति भोः, तिष्ठतु। चतुर्वादनपर्यन्तम् आनन्दं प्राप्तवान्। अहम् अद्य विलम्बेन उषितवान्। अहं मध्याह्ने उषितवान्। साक्षात् एकवादने भोजनशालाम् आगतवान्। अनन्तरं किमपि कक्षा अस्ति महोदयं विशेष्य विषये उक्तवान्। तस्मिन् विशेषवर्गे विशेषतया अहं निद्राम् अनुभूतवान्। दोषपूर्ण आचार अनन्तरं महोदय इक्त च त्वक्तु प्रत्ययम् उक्तवान्। परन्तु तान् विषयान् ग्रहीतुं मम मनसि रिक्तस्थानं किमपि नास्ति। अतिशयोक्तिः भवान् धन्यवादः भोः तिष्ठतु भोः तामसवर्गस्य विना भवन्तः सर्वे निद्रां कर्तुं न शक्नुवन्ति। सत्यवचनं हरे कृष्ण। मम नाम प्रमोदः। अहं धर्मस्य प्रतिनिधिः अस्मि। सर्वे शृणोतु। सत्यं वद धर्मं चर श्रुतिवचनम् इति। सात्विकजनाः वेदानुसारेण निष्काम सत्कर्माचरणं करोति। साधु सात्विकः भगवत्प्रीत्यर्थम् एव देवान् यजन्ते। यतः प्रसादः ध्रुवः तुलसीदासः च कृतवन्तः खलु। साधु धन्यवादः महोदय सर्वेभ्यो नमस्ते। अहं रजोगुण प्रतिनिधि। मम नाम अहंकारः। अतिशयोक्तिः मम नूतनायां घट्यां एपल् वाच् मध्ये व्याघ्र आसम्। अहङ्कार प्रतिदिनम् अहं केवल आर्गानिक् भोजनं खादामि। अहं मिथ्यावचनं आर्गानिक् भोजनं क्रेतुं मम नूतनेन टेस्ला कार्याने एव आपणं गच्छामि। यदा अहं मम टेस्ला यानं विपण्यायाः द्वारे स्थापयामि तदा जनाः मम यानं पश्यन्ति। अहं किमपि न वदामि, किन्तु अहं जानामि मम टेस्ला यानं बृहत् वक्तव्यं करोति इति। अहङ्कार क्रियासिद्धिः सत्त्वे भवति महतां न तु टेस्ला कारयाने। किं त्वया श्रुतं वा भगिनी समय नास्ति। इदानीं मां शृणोतु। अहं तामसगुणं प्रतिनिधि। अहम् अशौचं। सर्वे जनाः स्वच्छं सुव्यवस्थितं भवितुमर्हसि इति वदन्ति, परन्तु समयः कस्य अस्ति? प्रतिदिनं स्नानार्थं शौचाय च कस्य समयः अस्ति? अहम् आधुनिका महिला। तिष्ठतु। अहं मम शौचे किञ्चिदपि रुचिः नास्ति। अहं 3 दिनेषु एकवारं स्नानं करोमि। असत्य
मम उद्देश्यं यः मां पश्यति सः स्तब्धः भवेत् इति मम उद्देश्यम् अहमपि स्तब्धः अस्मि। तस्मात् मम मया केशान् उज्ज्वल बैंगनी वर्णं विविड् वैलेट् कलर् अहं केशं वर्णितोऽस्मि। भवन्तः दृष्टवन्तः? भवतः अभिप्रायं किम्? मम अभिप्रायः कमर्शियल् ब्रेक् आवश्यकम् अधुना। भगिनी धन्यवादः। मम नाम किरणः, अहं रजोगुणस्य प्रतिनिधिः। श्रीमन् शीघ्रं वदतु भवान्। 30 क्षणं ददातु महोदय। तामसः सात्विकगुणाभ्यां दौर्बल्यं दृश्यते, ताभ्यां गुणाभ्यां न कापि लाभः। रजोगुणात् कार्यप्रवृत्तिः भवति, कार्यप्रवृत्तिः धनसम्पादनस्य मूलसूत्रं खलु। धनं विहाय वसुन्धरा कथं चलति? धनेन दानम् अपि न शक्यते। यथा भगवद्गीतायां वयं श्रूयते, गौरवं प्राप्येत् दानात् न तु वित्तस्य सञ्चयात्। अद्य सायङ्काले जनार्दनमहोदय अपि उक्तवान्, दानाय अर्जनाय। अहम् एकम् उदाहरणं ददामि। समयः नास्ति महोदय, शीघ्रं करोतु। शीघ्रं 10 seconds। यदा प्रसिद्धः निवेशकः वारन् बफेट् स्वस्य सम्पत्तेः 90% दानाय दातुम् अघोषयत्, तदा बहवः जनाः तं प्रशंसां कुर्वन्तः। अतः राजगुणः एव सर्वश्रेष्ठः इति मन्ये। धन्यवादः। अर्धसत्यम्। नमस्तेभ्यः, वाग्देव्ये नमो नमः। कृष्णं वन्दे जगद्गुरुम्। अहं सत्त्वगुणप्रतिनिधिः, विनयः अस्मि। धर्माचरणेन एव पुण्यं सुखं च, वैराग्येन एव विवेकं, विवेकेन एव ज्ञानं, ज्ञानादेव तु कैवल्यं खलु। गीताचार्यः उच्यते, तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च, मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयम्। सत्यवचन महोदय, धन्यवादः। अस्माकम् आदिवसं वादविवादं कर्तुं नास्ति। सात्विकदलेन उत्तमः तर्काः प्रदत्ताः सन्ति, अतः सात्विकदलं विजेता इति अहं घोषयामि। अभिनन्दनम्। श्वः अस्मिन् समये पुनः मिलिष्यामः। धन्यवादः। शुभरात्रि।